कर्मफलव्यवस्था यथा धेनुसहस्रेषु वत्सो गच्छति मातरं तथा पुरा कृतं कर्म कर्तारमनुगच्छति। शेते सहशयानेन गच्छन्तमनुगच्छति नराणां प्राक्तनं कर्म तिष्ठेत्वधा सहात्मना यथा छाया तपो नित्यं सुसम्बद्धौ परस्परम् एवं कर्म च कर्ता च संश्लिष्टा वितरेतरम् यथैकेन न हस्तेन तालिका सम्प्रपद्यते तथोद्यमपरित्यक्तं न फलं कर्मणः स्मृतं पश्य कर्मवशात् प्राप्तं भोज्यकालेऽपि भोजनं हस्तोद्यमं विना वक्त्रे प्रविशेन्न कथञ्चन उद्यमेन विना राजन् न सिद्ध्यन्ति मनोरथाः कातरा इति जल्पन्ति यद्भाव्यं तद्भविष्यति यत्रोत्साहसमारम्भो यत्रालस्य विहीनता नयविक्रमसंयोगः तत्र श्रीरचला ध्रुवम् अनिन्द्यमनिन्दन्ति स्तुवन्ति अस्तुत्यमुच्चकैः स्वापतेयकृते मर्त्याः किं किं नाम न कुर्वते धर्मार्थं यस्य वित्तेह तस्यापि न शुभावः प्रक्षालनाधिपङ्कस्य दूरादर्शपर्शनं बलम्।